बिल्व वृक्षह अस्माकम्देशे पमित्रमत्वेन परिगण्यमानेशु वृक्षेशु बिल्वह अन्यतमह शिवस्य वाराधनावसरे बिल्वपत्राणाम उपयोगह क्रियते बिल्वपत्राणी मृदूनी कृषानीच भवंती शिवालयस्य अंगनेशु महत्सु उद्यानेशु च एते वृक्षाह दृष्यन्ते बिल्व वृक्षाह आरोपणंविनापी वद्धन्ते बिल्वपलंपी पवित्रमत्वेन परिगण्यते एतत्पलं संपत्तेहे सम्रुधेहेच प्रतीकं इत्यपी परिगण्यते अतह एतस्य फलस्य श्रीपलं इत्यपी नामा बिल्व वृक्षह हिंदी भाषया मराखी भाषया बंगाली भाषया च देल इती गुजराती भाषया बिली इती तमिल भाषया मलयाल भाषया च बिल्वं इती तेलुगु भाषया मारेडू इती च निदिश्यते सर्वदा अपी हरिद्वन्नेन शोभमानाह पिल्व व्रुक्षाह दशमीटराउन नत्यं यावत वद्धन्ति व्रुक्षस्य त्वत अस्थूला कंठक युक्ताच भवती शाखाह ग्रंथे युक्ताह भवंती वक्राकारिकाह अपी भवंती ताह हेमंतरुतो एतत्व व्रुक्षियानी पर्नानी पतंती वसंतकाले बिल्व व्रुक्षह पल्लवितह भवती हरितश्वेतवरना अभ्याम्युक्तानी एतत्व व्रुक्षियानी पुष्पानी गंधं प्रसारयंती बिल्व भलस्या आवरणं कींचि दिवा दुधं भवती अंतह स्थितह सारह कादनयोग्या भवती एतम सारं सम्षोष्य शर्करया तक्रेन च मिश्रीकृत्य ग्रीश्मकाले शीतकालपानियं निर्मीयते बिल्व व्रुक्षस्य पलानी पन्नानी त्वक मूलानी च अवशधी गुण युक्तानी भवंती बिल्व व्रुक्षाह समग्रे भारते दृष्यंते नारंग जंबीर व्रुक्षाह इव बिल्व व्रुक्षाह अपि रुटासी जातियह अस्ति